श्री दुर्गाष्टोत्तरशतनामस्तोत्रम्। ईश्वर उवाच। शतनाम प्रवक्ष्यामि शृणुष्व कमलानने, यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भव प्रीता भवानी भवमोचनी, आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी, पिनाकधारिणी चित्रा चण्डघण्टा महातपः, मनोबुद्धिरहङ्कारा चित्तरूपा चिताचितिः, सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी, अनन्ता भाविनी भाव्या भव्या भव्या सदा गतिः, शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा, सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी, अपर्णानेकवर्णा च पाटला पाटलावती, पट्टाम्बरपरिधाना कलमञ्जीररञ्जिनी, अमेयविक्रमा क्रूरा सुन्दरी सुरसुन्दरी, वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता, ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा, चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः, विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा, बहुला बहुलप्रेमा सर्ववाहनवाहना, निशुम्भशुम्भहननी महिषासुरमर्दिनी, मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी, सर्वासुरविनाशा च सर्वदानवघातिनी, सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा, अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी, कुमारी चैककन्या च कैशोरी युवती यतिः, अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा, महोदरी मुक्तकेशी घोररूपा महाबला, अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी, नारायणी भद्रकाली विष्णुमाया जलोदरी, शिवदूती कराली च अनन्ता परमेश्वरी, कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं पठेन्नित्यं दुर्गा नाम शताष्टकं, नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तिनमेव च, चतुर्वर्गं तथा चान्ते लभेन्मुक्ति च शाश्वतीम्। कुमारीं पूजयित्वा तु धात्वा देवीं सुरेश्वरीं, पूजयेत्परया भक्त्या पठेन्नाम शताष्टकम्, तस्य सिद्धिर्भवेद्देवी सर्वैः सुरवरैरपि। राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण, विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः। भौमावास्या निशामग्रे चन्द्रे शतभिषां गते, विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम्। इति श्रीविश्वसारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रं समाप्तम्।